निर्विद्यमानानां वयं योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम् इति वर्तते। न केवलं तव एतन्निर्णीतम् अपि तु सर्वयोगिनामपि एतन्निर्णीतं वर्तते। किम् एतत् तद् तदहं ते अभिदास्यामि पूर्णषड्गुणत्वात् पुरुषः। पुरुषो नाम कः? पूर्णषड्गुणत्वात् पुरुषः भगवान्। तद्भक्ताः पूरुषिकाः इति उच्यन्ते। तेषां मध्ये महान् भवान् महापूरुषिकानां मध्ये महान् वर्तते भवान्। अतः महापूरुषिकः भवान् इति वर्तते। क्वचित् पाठे महान् इति वर्तते। महापूरुषिकः तेषां मध्ये महान् भवान् यस्मात् तस्मात् तदहं भागवते प्रतिपादितम् अर्थं श्रद्धताम्। अहं भागवतं नाम यदाख्यानम् अधीतवान् तत् अहं ते तुभ्यम् अहम् अभिदास्यामि इति उक्तम्। इति शुकाचार्यः परीक्षित राजम् उद्दिश्य एतत् वदति। अहं ते अभिदास्यामि महापूरुषिको भवान् यत्र श्रद्धताम् आशु स्यान्मुकुन्दे मतिः सती इति उक्तम्। अत्र एतदुच्यते श्रीमद्भागवत ग्रन्थस्य इदानीं कुतो वा भवान् अभिदास्यति? अन्त्यकाले किं श्रोतव्यम् इति मया पृष्टम्। तदानीं भवान् वदति इदानीम् अहं भागवतम् अभिधास्यामि इति भवान् उक्तवान्। एवञ्च अन्तिमकाले मरणे यदा मरणं सन्निहितं भवति तस्मिन् मरणे सन्निहिते काले श्रीमद्भागवतस्य श्रवणं कुतः श्रोतव्यम् इति चेत् तद् अत्र उच्यते स्यान्मुकुन्दे मतिः सती इति उक्तम्। यदि मरणसन्निहिते काले अस्माकं किम् आवश्यकं जीवने इति चेत् मरणकाले भगवतः स्मरणं भवेत्। भगवती श्रीकृष्णे अस्माभिः का प्रार्थना विधेया सर्वदा इति चेत् मरणे सन्निहिते सति अस्माकं मनसि भगवतः स्मरणं भवेत् इत्येव अस्माभिः प्रार्थितव्यम् इति उक्तम्। अतः मरणे सन्निहिते सति तस्मिन् काले भगवतः स्मरणं कथं वा जायते इति चेत् यदि भागवतं श्रूयते तर्हि भगवत् स्मरणं जायते। यतः भागवते श्रीकृष्णस्य कथा वर्तते। अतः श्रीकृष्णः तत्कथायाः श्रवणेन मनसि श्रीकृष्णस्य स्मरणम् अत्यधिकं जायते। अतः मरणकाले अस्माभिः श्रीकृष्णस्य स्मरणार्थम् अन्यद् यद्यद् अस्माभिः कर्तुं वयम् इच्छामः परन्तु तत्सर्वं कर्तुं नैव शक्यते। तदानीम् इन्द्रियपाटवराहित्यं भवति। इन्द्रियेषु सामर्थ्यं न सिद्ध्यति। अतः सुलभरूपेण अस्माभिः भगवत्कथा श्रवणीया इति उच्यते, श्रोतव्या इति उच्यते। यत्त श्रद्धताम् आशु स्यान्मुकुन्दे मतिः सती तदेव उक्तम्। अतः संसार निवृत्तिरूप मोक्षस्य निश्चित तदेव उक्तम्। अतः अस्माभिः तदानीं भागवतस्य श्रवणं करणीयम् इति एतावदुक्तम्। एतन्निर्विद्यमानानाम् इच्छताम् अकुतो वयं योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनम्। कीदृशाम् अधिकारिणाम् एतद् ग्रन्थश्रवणादिकं कर्तव्यतया शास्त्रे निर्णीतम्। कः इदानीं भागवतं श्रोतुम् अर्हति मरणकाले सन्निहिते सति?
किं सर्वैरपि श्रीमद्भागवतं श्रोतुं शक्यते वा तदानीं? यतः बहूनां जनानां मरणे सन्निहिते सति मया इदानीं त्वाम् उद्दिश्य श्रीमद्भागवतम् अहम् अभिधास्यामि इति यः कोऽपि पुरुषः पण्डितः विद्वान् अथवा सज्जनः आगत्य यदि वदति तर्हि इदानीं रष्या देशीयो वा अन्यदेशीयो वा सः पुरुषः वाट् इस् दिस् भागवत, वै यू आर् टेलिङ्ग्? They are asking like this. They may ask like this. एवमेव पृच्छन्ति भागवतं, वाट् इस् भागवत, किं तद् भागवतं नाम, why you want to say that one? अतः सर्वेषां प्रति इदं भागवतम् अहं वदामि इति यदि कथ्यते अस्माभिः तदानीं ते श्रोतुं न इच्छन्ति। अतः अधिकारिणः के इति चेत् शास्त्रे कर्तव्यतया निर्णीतम् इत्यपेक्षायाम् अत्र अधिकारिणः दर्शयति एतन्निर्विद्यमानानाम् इच्छताम् अकुतो भयम् एतत् हरेर्नामानुकीर्तनम् इति वर्तते। हरेः नामानुकीर्तनम्, हरिनामस्मरणम्, हरिनामकीर्तनम् अन्तिमकाले कर्तव्यं भवति। कैः कर्तव्यम् इति चेत् सोऽहम् अहं नाम विदेव, अहं नाम विदेव अस्मि इत्यादौ तस्य ग्रन्थे एवं प्रयोगदर्शनात् अत्र नामशब्दः ग्रन्थपरः। अत्र हरिविषयकग्रन्थश्रवणादिकं हरेर्नामानुकीर्तनम् इति वर्तते। अत्र भागवते हरेः नामानुकीर्तनम् इति उक्तम्। इदानीं शुकाचार्यः वदति अहं भागवतग्रन्थम् अहम् अभिधास्यामि इति उक्तवान्। एवञ्च अत्र हरेर्नामानुकीर्तनम् इति वर्तते। नामस्मरणं करणीयं, नामस्य संकीर्तनं भजनं करणीयम् अन्तिमकाले इति अत्र उच्यते। किं वैरुध्यं, कुतः एवं विरुद्धम् उच्यते इति चेत् अतः उच्यते अत्र नामशब्दः ग्रन्थपरः। अतः हरेः नामानुकीर्तनं नाम हरिग्रन्थानुकीर्तनम् इत्यर्थः। सोऽहं नाम विदेव अस्मि, सोऽहं सः अहं नाम विदेव अस्मि इत्यादि स्थले अहं नाम इति ग्रन्थे अर्थे नामशब्दस्य प्रयोगः दृश्यते। अतः अत्रापि हरेर्नामानुकीर्तनम् इत्यस्य अर्थः कः? हरेः ग्रन्थानुकीर्तनम्। हरेः ग्रन्थः कः? श्रीमद्भागवतम्। एवञ्च हरिविषयकग्रन्थश्रवणादिकं करणीयम् इत्यर्थः। हरेर्नामानुकीर्तनं नाम अन्तिमकाले भजनं करणीयं, तालं स्वीकृत्य भजनं करणीयम् इति नार्थः। यतः अस्माकं वृद्धाप्यसन्दर्भे स्मृतिः नष्टा भवति, स्मरणशक्तिः नश्यति, अनन्तरम् उच्चस्वरूपेण वक्तुमपि न वयं पारयामः, कण्ठे त्राणं शक्तिः न भवति। तदानीम् अतः केवलं श्रोतव्यं भवति। यदि श्रवणशक्तिर्न भवति तर्हि श्रोतुमपि न शक्यते। अतः भगवती अन्तिमकालपर्यन्तमपि अस्माकं श्रवणशक्तिः भवेत् इति प्रार्थना करणीया आरम्भे। अतः यदि श्रवणशक्तिर्भवति तर्हि अन्तिमकाले श्रीमद्भागवतग्रन्थस्य कथायाः श्रवणं कर्तुं शक्यते। अतः हरिविषयकग्रन्थश्रवणं तदेव उच्यते। अन्यः अधिकारी कः भवति इति चेत् निर्विद्यमानानां नाम किं? सांसारिकक्लेशैः विरज्यमानानाम् इत्यर्थः। सांसारिकक्लेशैः मुक्तानाम् अर्थात् अन्तिमकाले अस्माभिः किं करणीयम् इति अत्र उच्यते। अनेन शब्देन किं करणीयं? तदानीं
उच्चरूपेण सन्न्यस्तोऽहं सन्न्यस्तोऽहं सन्न्यस्तोऽहम् इति उक्त्वा सर्वेभ्यः वस्तुभ्यः सन्न्यासः स्वीकरणीयः। अर्थात् सर्वमपि एतद् वस्तु गृहादिकं यद्यद् वस्तु वर्तते एतत् न मदीयम् इति तदानीं भावना भवेत्। सर्वेभ्यः वस्तुभ्यः सन्न्यासः तदानीम् अस्माकं मनसि भवेत्। तदानीं किं भवति? संसारक्लेशः न भवति। अर्थात् वैराग्यं भवेत् इत्यर्थः। सर्वेषु वस्तुषु विरागः भवेत्। तद्विहाय अन्तिमकालेपि मया नूतनतया कार् वाहनं गृहीतमस्ति, तत् कथमस्ति, अथवा गृहं तत्र यन्निर्मितं वर्तते तत्र कश्चन दोषः वर्तते, सः दोषः परिमार्जनीयः, अतः एवं करणीयम् इत्यादि सूचना तदानीं न देया। अतः वैराग्यं समाश्रयणीयम्। सर्वेभ्यः वस्तुभ्यः निस्पृहत्वम् आवश्यकं सर्वेषु वस्तुषु। अतः तदेव उच्यते निर्विद्यमानानाम् इति तदेव उक्तम्। संपादित वैराग्यानाम् इत्यर्थः। अनन्तरम् अकुतो भयम् इति वर्तते। अकुतो भयं न विद्यते कुतोपि भयं यस्मिन् सः अकुतो भयः। अकुतो भयः नाम किम्? यत् प्रदेशं प्राप्य अस्माभिः किमपि अस्माकं भयमेव न भवति, कस्मादपि अस्माकं भयं न भवति, अकुतो भयः तदानीं सः भवति। एवं चेत् यदि स्वर्गं प्रति गच्छामः तदानीमपि अस्माकं भयं भवत्येव। कदा वा अस्माकं पुण्यं सर्वं विनष्टं भवति इति चिन्ता भवति। अतः यदि मोक्षं प्रति यदा गच्छामः, मोक्षं यदि वयम् इच्छामहे तदानीं पुनः भयं न भवति इति उक्तम्। अतः मोक्षमिच्छतां योगिनां शमदमादिरूपयोगवतां इच्छताम् अकुतो भयम् इच्छताम् अर्थात् मोक्षः वर्तते, मोक्षमिच्छताम् अस्माकं मोक्षः भवेत् इति यस्य मनसि इच्छा वर्तते सः अकुतो भयः भवति, कस्मादपि तस्य भयमेव न भवति। अन्येन तव कार् वाहनम् अपहृतम् इति यदि वदति तदानीम् आगत्य भवतु नाम अस्माकं चिन्ता नास्ति। यतः मम इदानीम् इष्टं किं? मोक्षः। अतः अस्माकं भयमेव न तदानीं न भवति। एवञ्च अकुतो भयत्वं प्रति कारणं किं? मोक्षेच्छा। यदि मोक्षे वयम् इच्छां प्रदर्शयामः तर्हि अस्माकं भयं कस्मादपि न भवति। तदानीं तादृश अकुतो भयम् इच्छतां शमदमादिरूपयोगवतां निर्णीतं कर्तव्यतया शास्त्रे निर्धारितं। किं निर्धारितं? तैरपि निर्धारितं वर्तते। किं? मरणे सन्निहिते सति श्रीमद्भागवतग्रन्थस्य श्रवणं करणीयम् इति तैरपि निर्णीतं वर्तते। अतः अन्तिमकाले अस्माभिः श्रीमद्भागवतं श्रोतव्यम्। आचार्य उच्यते। हरे नमः। अकुतो भयम् इति शब्दस्य विग्रहवाक्यं किम्? न विद्यते कुतोपि भयं यस्मिन् सः। यस्मिन् सः अथवा यस्मात् सः इति उभयं भवति। यस्मिन् सः अथवा यस्मात् सः। अस्तु। कुतोपि इत्यत्र कुतोपि इति वर्तते किल? कुतोपि этот нань बहुव्रीहि समासः। एवं बहुव्रीहि समासः। नञ् कुतोपि भयं न भवति यस्मात्
सः अथवा यस्मिन् सः अकुतो भयः अत्र अकुतो भयः इति इदानीं पुरुषं प्रति उच्यते अतः यस्मिन् इति उच्यते अत्र विशेषणः यस्मिन् इति तथा उच्यते किन्तु अकुतो भयः yes, किन्तु अत्र अकुतो भयम् इति भगवत् कीर्तनविशेषणं न यतः अकुतो भयम् इति अकुतो भयं नाम मोक्षम् इति उच्यते अत्र मोक्षम् मोक्षे कस्मादपि भयं नास्ति अतः यस्मिन् सः इति मोक्षः यदि मोक्षं प्रति गच्छामः तर्हि अकुतो भयम् इच्छताम् इति वर्तते अत्र अकुतो भयम् इच्छताम् इत्यस्य अर्थः कः मोक्षम् इच्छताम् इति अर्थः उपवर्णितः एवञ्च मोक्षे न विद्यते कुतोपि भयं यस्मिन् सः मोक्षः तमिच्छताम् पुरुषाम् इत्यर्थः समीचीनं किल एवं वैराग्यादि साधन सामग्रीवतां योगिनां हरेर्नामानुकीर्तनम् इति वर्तते हरेर्नामानुकीर्तनं नाम किं नामस्मरणं संकीर्तनं भजनम् एवं वा नैव अत्र नामशब्दस्य ग्रन्थः इत्यर्थः अतः हरेर्नामानुकीर्तनं यत् एतत् अन्ते हरिस्मरणकारणम् एवञ्च हरिस्मरणं प्रति कारणं किं नामानुकीर्तनं ग्रन्थः श्रोतव्यः अर्थात् श्रीमद्भागवत ग्रन्थं श्रोतव्यम् अर्थात् श्रीमद्भागवते भगवती कथा विराजते सा कथा किं भवति अस्माकं सर्वदापि कथा किं क्रियते कथा अस्माकं मानसम् आकर्षति अन्यत् सर्वं आकर्षकं न भवति तदानीं कथा पुनः किं करोति मनसः आकर्षणं करोति अतः तदानीं कथा श्रोतव्या इति उच्यते यदि कथा श्रूयते तर्हि पूर्णरूपेण अस्माकं मनः आवृणोति कः श्रीकृष्णः श्रीकृष्णस्य भागवते किम् उक्तम् मत्स्य कूर्म वराह नृसिंह वामन परशुराम राम कृष्ण बुद्ध कल्कि इत्यादि अवताराणां कथाः अत्र निरूपिताः सन्ति अतः भगवतः स्मरणं विशेषरूपेण कथायाः श्रवणेन अस्माकं मनसि स्थिरतया भासते स्मरणं स्थिरतया तिष्ठति एतन्निर्विद्यमानानां इच्छताम् अकुतो भयं योगिनां नृपनिर्नीतं हरेर्नामानुकीर्तनं हे नृप योगिनाम् अकुतो भयम् इच्छतां योगिनां एतत् निर्नीतम् अकुतो भयम् इच्छतां निर्विद्यमानानां योगिनां एतत् निर्णीतं किं निर्णीतम् एतत् नाम हरेर्नामानुकीर्तनं निर्णीतम् निर्णीतं किं निर्णीतं हरेर्नामानुकीर्तनं निर्णीतं केषां हरेर्नामानुकीर्तनं निर्णीतं योगिनां कीदृशानां योगिनां निर्विद्यमानानां पुनः कीदृशाम् अकुतो भयम् इच्छताम् एवञ्च अकुतो भयम् इच्छतां निर्विद्यमानानां योगिनां हरेर्नामानुकीर्तनं एतत् हरेर्नामानुकीर्तनं निर्णीतम् इत्यर्थः तदुच्यते अत्र वैराग्यं मुमुक्षा शमदमादि संपत्तिश्च इति यानि अधिकार विशेषणानि शास्त्रे प्रसिद्धानि तान्येव उक्तानि इति अस्माभिः ज्ञातव्यम् एवं किल शास्त्रे अधिकारिणां विशेष अथातो ब्रह्मजिज्ञासा इति वर्तते अथ अनन्तरम् इत्यस्य अर्थः कः अधिकारप्राप्त्यनन्तरम् अधिकारः कः शमदमादि साधन संपत्
वैराग्यं मुमुक्षा इति अधिकारः। एतादृश अधिकारप्राप्त्यनन्तरम् अतः मोक्षाख्यप्रयोजनसद्भावात् सिद्धे व्युत्पत्तिसद्भावात् इत्यादि बहवः अर्थाः निरूपिताः। ब्रह्मजिज्ञासा कर्तव्या। जिज्ञासा शब्दस्य विचारे लक्षण एवञ्च ब्रह्मविषयकविचारः कर्तव्यः इति सूत्रार्थः। अत्र अधशब्दस्य अर्थः कः? अधिकारप्राप्त्यनन्तरम्। अधिकारो नाम कः? अयमेव अधिकारः। यदि अधिकारः वर्तते वयं किं भवामः तदानीम्? अधिकारिणः वयं भवामः। अहम् अधिकारी भवामि तदानीम्। किं प्रमत्तस्य बहुभिः परोक्षैः हायनैरिह परं मुहूर्तं विदितं घटते श्रेयसे यतः। एतदपि उक्तम्। किं प्रमत्तस्य बहुभिः परोक्षैः हायनैः यः। अत्र हायनैः, हायनं नाम वत्सरं वर्षम् इत्यर्थः। हायनैः वत्सरैः वर्षैः परोक्षैः आगामिभिः हायनैः वत्सरैः बहुभिः प्रमत्तस्य किं ननु भगवद्विषयग्रन्थश्रवणादिकम् अत्यंत परीक्षित राजः वर्तते किल। सः इदानीं वदति 7 दिनपर्यन्तं मम आयुः वर्तते, एवञ्च अहम् अल्पायुः। एतस्मिन् प्रसंगे अहं भागवतं श्रोतुं कथम् अहं शक्नोमि इति सः पृष्टवान् पूर्वम्। इदानीं तस्य उत्तरत्वेन शुकाचार्यः वदति भगवद्विषयग्रन्थश्रवणादिकम् अत्यन्त अल्प आयुषः मम कथं घटते इति किल तव शङ्का। सा शङ्का मास्तु। कुतः? किं प्रमत्तस्य बहुभिः परोक्षैः हायनैर्यः। यः प्रमत्तः वर्तते, प्रकर्षेण मत्तः, संसारे एव निबद्धः, संसार विषयेषु यः अभिलाषी वर्तते, तस्य पुरुषस्य परोक्षैः आगामिभिः बहुभिः वर्षैः किं प्रयोजनं? किमपि प्रयोजनं नास्ति। यतः बहूनि वर्षाणि यदि भवन्ति तदापि सः किं करोति? पुनः पुनः विषयभोगं करोत्येव। अतः यः प्रमत्तः वर्तते, सः प्रमत्तः यः वर्तते, सः बहुभिः आगामिभिः वर्षैः अपि तस्य प्रयोजनं किमपि नास्ति। यतः सः सुष्ठु न उपयुज्यते, तेन सुष्ठु न उपयुज्यते कालः। यतः अतः येन परं मुहूर्तं विदितं घटते श्रेयसे यतः। अतः उच्यते अतएव श्रेयो घटनशून्यैः आगामिभिः हायनैः वत्सरैः किं? यतः येन यत्तावत् विदितेन मुहूर्तेन एकं मुहूर्तं तव आयुः अवशिष्टम् इति यदि ज्ञानम् अस्माकं भवति तेनैव अलम्। तदानीम् एव तदेव उच्यते परं मुहूर्तं विदितं चेत् एकं मुहूर्तं तव आयुः वर्तते इति यदि देवः वदति, यदि ज्ञानमस्माकं भवति तर्हि श्रेयसे घटते यतः इति उक्तम्। अतः यतः येन विदितेन मुहूर्तेन श्रेयसे घटते, श्रवणादिरूप श्रेयसे घटते यतते। तदेकं विदितं मुहूर्तं घटिकाद्वयमपि, घटिकाद्वयं मुहूर्तम् इत्युच्यते। घटिकाद्वयमपि एकं मुहूर्तम् अपि परम् उत्तमं सार्थकं भवति। यतः किं करोति?
घटिकाद्वयम् एकमुहूर्तं किं करोति सः पूर्णरूपेण मनः निधाय श्रीमद्भागवतस्य दशमस्कन्धस्य श्रीकृष्णस्य कथां शृणोति सः तावता अलम् अन्तिमकाले किं कृतं तेन श्रीमद्भागवतस्य कथा श्रुता तेन किं सञ्जातं भगवान् श्रीकृष्णः तस्य मनसि स्थितः भगवतः श्रीकृष्णस्य स्मरणं सञ्जातं तावता सर्वं प्रयोजनम् उपलब्धम् तद्विहाय 50 वर्षाणि वर्तन्ते मम इति यदि ज्ञानं भवति तर्हि किं प्रयोजनं यतः प्रमत्तस्य संसारे एव निबद्धः निमग्नः सः विषय अभिलाषी वर्तते भगवदभिलाषी न सः एवञ्च तस्य बहुभिः हायनैः किं प्रयोजनं किमपि प्रयोजनं न भवति इति उक्तम् अतएव उदाहरणं दीयते खट्वाङ्गो नाम राजर्षिः ज्ञात्वा यत्ताम् इह आयुषः मुहूर्तात् संगमुत्सृज्य गतवान् अभयं हरिम् एतदुच्यते एतमर्थम् आख्यानेन दृढयति इदानीं शुकाचार्यः सः वदति खट्वाङ्गः इति कश्चन प्रख्यातः राजः आसीत् प्रख्यातः राजा आसीत् सूर्यवंशे खट्वाङ्गः आगच्छति श्रीरामचन्द्रस्य रामचन्द्रात् पूर्वमेव खट्वाङ्गः इति सः खट्वाङ्गः किं कृतवान् खट्वाङ्गः देवलोकं प्रति गतः सः देवतानां युद्धे साहाय्यम् आचरितवान् बहुकालं युद्धं कृत्वा श्रान्तः सन् अनन्तरं स्वर्गात् सः प्रतिनिवृत्तः तदानीं देवानां पुरतः सः पृच्छति सः वदति देवानां समीपे मया पुनः एतावत् पर्यन्तं भगवदनुग्रहेण देवतानां साहाय्यार्थं मया युद्धं समाचरितं वर्तते दैत्यान् सर्वान् अहं निहतवान् मया किमपि ज्ञानसाधनं मोक्षसाधनं किमपि मया न सम्पादितं न आचरितम् अतः कृपया देवाः भवन्तः मां प्रति कथयन्तु मम आयुः कियद्वर्तते येन ज्ञातेन तस्य आयुषः सार्थक्यम् अहं करोमि इति उक्तवान् तदानीं देवाः ऊचुः किम् ऊचुः एकं मुहूर्तं तव आयुः वर्तते अर्थात् घटिकाद्वयपर्यन्तं तव आयुः वर्तते तेन तव मरणम् आगच्छति इति उक्तवन्तः तत्क्षणं सः खट्वाङ्गः किं कृतवान् सर्वं राज्यं विसृज्य वैराग्यं प्राप्य पूर्णरूपेण स्वकीयं मनः भगवति निक्षिप्तवान् तेन सः खट्वाङ्गः मोक्षं प्राप्तवान् अतः एवञ्च एकं मुहूर्तम् आयुः वर्तते इति ज्ञात्वा सः खट्वाङ्गः भगवति मनः निधाय मानसं निधाय भगवति सः यदि मोक्षं प्राप्नोति यदि सः तर्हि एकसप्ताहपर्यन्तं तव आयुः वर्तते एवं चेत् कुतः मोक्षः सम्पादितुं न शक्यो भवति अतः अत्र कालस्य गणना मुख्या न भवति किन्तु कालः कथम् अस्माभिः यापनीयः कथम् अस्माभिः कालः उपयुज्यते इति अत्र प्राधान्यम् आवहति अतः सप्ताहदिनपर्यन्तं 7 दिनपर्यन्तं तव आयुः वर्तते
अतः श्रीमद्भागवतग्रन्थं पूर्णरूपेण श्रुत्वा मोक्षं प्राप्नुहि इति शुकाचार्यः वदति। खट्वाङ्गो नाम राजर्षिः ज्ञात्वा इयत्तां यः आयुषः इयत्तां ज्ञात्वा खट्वाङ्गो नाम राजर्षिः मुहूर्तादेव संगम उत्सृज्य राज्ये संगम राज्यसंगम संगम नाम राज्यादि स्नेहं विसृज्य अभयं हरिम अभयं न विद्यते भयं यस्मात् इत्यभयरूप मोक्षपदम् अभयरूप मोक्षपदम् अभयम् इति वर्तते। अतः अभयं मोक्षपदम् अभयं हरिं खट्वाङ्गो हि राजा देवपक्षे स्थित्वा दैत्यान् अजनयत् ततः प्रसन्नैर्देवैः वरं वृणीष्व इत्युक्ते तेन उक्तं प्रथमं तावन् मम आयुः कियद्वर्तते इति कथ्यताम् इति उक्तवान्। ततो देववरैः उक्तं तत्तु मुहूर्तमात्रम् अवशिष्टमस्ति तव इत्युक्तवन्तः। ततः भीतः सन् अतिशीघ्रं भूमागत्य मुहूर्तकाले एव पारलौकिकं सम्पादितवान् इति इमाम् आख्यायिकाम् उक्तवान् शुकाचार्यः। आचार्य अतः पूर्णरूपेण स्वकीयं मनः भगवति दत्तवान्। वदतु। यत्वा इयत्ताम् एतत् किं रूपम्? इयत् इति वर्तते किल। यत् इयत् इत्यस्य this much. like तावत् यावत् तावत् एतावत् अवशिष्टम् इति उच्यते किल। एतावत् धनं तद्वेदय इयत् धनम् इयत्ता इयतः भावः इयत्ता सर्वनाम इयत्ताम् इति इयत्ता इयत्ते इयत्ताः स्त्रीलिङ्ग शब्दः धर्मवाचक शब्दः। आयुषः इयत्ताम् इत्यर्थः। तदेव उच्यते। इयत्तां नाम मर्यादाम् इत्यर्थः। मर्यादा इति उच्यते। मर्यादां ज्ञात्वा इयत्तां ज्ञात्वा मर्यादां ज्ञात्वा राज्यादिसंगम् उत्सृज्य हरिम् उद्दिश्य इन्द्रियाणि च दत्त्वा अभयलक्षणं मोक्षं गतवान् इत्यर्थः। त्यागो विहापितं दानम् उत्सर्जन विसर्जने इति अभिधानकोशः वदति। अभयं नाम पुरुषार्थरूपं हरिं गतवान् इति वा अर्थं वक्तुं शक्यते। अभयं हरिं गतवान् इत्यपि अन्वयः भवति। अभयं हरिं नाम पुरुषार्थरूपं हरिं न विद्यते भयं यस्मात् तत् अभयं तत्र हरिः अभय पुरुषार्थरूपं हरिं गतवान् इत्यपि अर्थः अत्र वर्णितुं शक्यते। हरये नमः। श्रीकृष्णार्पणमस्तु। हरे नमः। हरे नमः। हरे नमः।